कर्तव्यनिष्ठः उद्यानपालकः। एकः उद्यानरक्षकः आसीत्। तस्य नाम रामदासः आसीत्। सः स्वकर्तव्यपालने अतीव सावधानः आसीत्। सः शनैः वृद्धः अभवत्। तथापि स्वकर्तव्यपालने, वृक्षसिञ्चने, पादपारोपणे सः पूर्णतः सावधानः आसीत्। तस्य उद्याने अनेके आम्रवृक्षाः, निम्बवृक्षाः, विल्ववृक्षाः च आसन्। एकदा सः आम्रवृक्षारोपणे तल्लीनः आसीत्। ग्रीष्मकालस्य प्रचण्डे आतपे तमेवं कार्यं कुर्वन्तं दृष्ट्वा एकः युवकः तमवदत्। हो रामदास, त्वं तु वृद्धः, किमर्थं परिश्रमं करोषि? अपि च यदा एषः आम्रवृक्षः फलिष्यति, त्वम् अस्य फलानि खादितुं जीवितः भविष्यसि वा न वा? अतः अलं परिश्रमेण। रामदासः हसित्वा अवदत्, भो महाभागा, एतान् फलयुक्तान् वृक्षान् पश्य। एते वृक्षाः मया न आरोपिताः, तथापि अहम् एतेषां वृक्षाणां फलानि विक्रीय स्वपरिवारस्य पालनं करोमि। यथा अहम् एतेषां फलानि खादामि, तथैव अन्ये अपि मया आरोपितानां वृक्षाणां फलानि खादिष्यन्ति। एवं विचिन्त्य अहं सन्तुष्टः अस्मि। रामदासस्य उत्तरं श्रुत्वा सः युवकः तस्य परोपकारभावनया, तस्य कर्तव्यनिष्ठया च आश्चर्यचकितः अभवत्। लज्जितः भूत्वा सः तस्मात् स्थानात् अचलत्। अनया एव भावनया अस्माभिः अपि नित्यम् अधिकाधिकं पादपाः आरोपणीयाः। वयं तेषां वृक्षाणां फलानि खादिष्यामः वा न वा इति चिन्ता तु नैव करणीया।